सहस्रनामस्तोत्रम् ध्यानम् ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलचलं सर्वधी साक्षिभूतं साईनाथं त्रिगुणरहितं सद्गुरुं तं नमामि। अखण्ड सच्चिदानन्द चाखिल जीववत्सलः अखिल वस्तुविस्तार चाक्बराज्ञाभिवन्दितः अखिल चेतनाविष्टा चाखिल वेदसम्प्रदः अखिलाण्डे स्वरूपोऽपि पिण्डे पिण्डे प्रतिष्ठितः अग्रणीरज्ञभूमा च अगणितगुणस्तथा अघौघसन्निवर्ती च अचिन्त्य महिमाचलः अच्युतश्च तथाजश्च अजातशत्रुरेव च अज्ञानतिमिरान्धानां चक्षुरुन्मीलनक्षमः आजन्मस्थितिनाशश्च अणिमादिविभूषितः अत्युन्नतधुनीज्वाला माज्ञयैव निवर्तकः अत्युल्बण महासर्पादपि भक्तसुरक्षिता अतितीव्रतपस्तप्ता चातिनम्रस्वभावकः अन्नदान सदानिष्टः अतिथिभुक्तशेषभुक् अदृश्यलोकसञ्चारी अदृष्टपूर्वदर्शिता अद्वैतवस्तुतत्त्वज्ञः अद्वैतानन्दवर्षकः अद्भुतानन्तशक्तिश्च अधिष्ठानो ह्यधोक्षजः अधर्मतरुच्छेता च अधियज्ञः स एव च अधिभूतोऽधिदैवश्च तथाध्यक्ष इतीरितः अनघोऽनन्तनामा च अनन्त गुणभूषणः अनन्तमूर्त्यनन्तश्च अनन्तशक्तिसंयुतः अनन्ताश्चर्यवीर्यश्च नह्लक अतिमानितः अनवरत समाधिस्थः अनाथ परिरक्षकः अनन्यप्रेमसंहृष्टा गुरुपाद विलीनहृत् अनाधृताष्टिसिद्धिश्च अनामयपदप्रदः अनादिमत्परब्रह्मा अनाहतदिवाकरः अनिर्देश्य वपुश्चैष अनिमेषेक्षितप्रजः अनुग्रहार्थमूर्तिश्च अनुवर्तितवेङ्कूसः अनेकदिव्यमूर्तिश्च अनेकाद्भुतदर्शनः अनेकजन्मजं पापं स्मृतिमात्रेण हारकः अनेकजन्मवृत्तान्तं सविस्तारमुदीरयन् अनेकजन्मसम्प्राप्ता कर्मबन्धविदारणः अनेकजन्मसंसिद्ध शक्तिज्ञानस्वरूपवान् अन्तर्बहिश्च सर्वत्र व्याप्ताखिलचराचरः अन्तर्हृदय आकाशः अन्तकालेऽपि रक्षकः अन्तर्याम्यन्तरात्मा हि अन्नवस्त्रेप्सितप्रदः अपराजितशक्तिश्च अपरिग्रहभूषितः अपवर्गप्रदाता च अपवर्गमयो हि सः अपान्तरात्मरूपेण
स्रष्टुरिष्टप्रवर्तकः अपावृतकृपागारो अपारज्ञानशक्तिमान् तथा पार्थिवदेहस्थः अपां पुष्पनिबोधकः अप्रपञ्चो प्रमत्तश्च अप्रमेय गुणाकारः अप्राकृतवपुश्चैव अप्राकृतपराक्रमः अपार्थितेष्टदाता वै अब्दुल्लादिपरागतिः अभयं सर्वभूतेभ्यो ददामीति व्रती च सः अभिमानातिदूरश्च अभिषेकच्च मत्कृतिः अभीष्टवरवर्षी च अभीक्ष्ण दिव्यशक्तिभृत् अभेदानन्दसन्धाता अमर्त्योऽमृतवाक्श्रुतिः अरविन्ददलाक्षश्च तथा मितपराक्रमः अरिषड्वर्गनासी च अरिष्टघ्नोर्हसत्तमः अलभ्यलाभसन्धाता अल्पदानसुतोषितः अल्लानाम सदा वक्ता अलं बुद्ध्या स्वलङ्कृतः अवतारित सर्वेषु अवधीरितवैभवः अवलम्ब्य स्वपादाब्जः अवलीयेति विश्रुतः अवधूताखिलोपाधि अविशिष्टः स एव हि अवशिष्टः स्वकार्यार्थे त्वक्तदेहं प्रविष्टवान् अवाक्पाणिपादोरुः अवाज्ञानसगोचरः अवाप्तः सर्वकामोऽपि कर्मण्येव प्रतिष्ठितः अविच्छिन्नाग्निहोत्रश्च अविच्छिन्नः सुखप्रदः अवेक्षितदिगन्तस्थः प्रजापालननिष्ठितः अव्याजकरुणासिन्धु रव्याहतेष्टिदेशगः अव्याहृतोपदेशश्च अव्याहतः सुखप्रदः अशक्यशक्यकर्ता च अशुभासा यशुद्धिकृत् अशेषभूतहृत्स्थाणुः अशोकमोहशृङ्खलः अष्टैश्वर्ययुतत्यागी अष्टसिद्धिपराङ्मुखः असंयोगयुक्तात्मा असङ्गा दृढशस्त्रभृत् असङ्ख्येयावतारेषु ऋणानुबन्धिरक्षितः अहं ब्रह्मस्थितप्रज्ञः अहं भावविवर्जितः अहं त्वञ्च त्वमेवाहमिति तत्त्वप्रबोधकः अहेतुककृपासिन्धु रहिंसा निरतस्तथा अक्षीणसौहृदोक्षयः तथा क्षयसुखप्रदः अक्षरादपि कूटस्था दुत्तमः पुरुषोत्तमः आखुवाहनमूर्तिश्च आगमाद्यन्तसन्नुतः आगमातीतसद्भावः आचार्यपरमस्तथा आत्मानुभवसन्तुष्टो आत्मविद्याविशारदः आत्मानन्दप्रकाशश्च आत्मैव परमात्मदृक् आत्मैक सर्वभूतात्मा आत्मा रामः स आत्मवान् आदित्यमध्यवर्ती च आदिमध्यान्तवर्जितः आनन्द परमानन्दः तथानन्दप्रदो हि सः आनागमादृताज्ञश्च आनतावननिवृत्तिः आपदामपहर्ता च आपद्बान्धवः एव हि
आफ्रिकागतवैद्याय परमानन्ददायकः आयुरारोग्यदाता च आर्तत्राणपरायणः आरोपणापवादैश्च मायायोगवियोगकृत् आविष्कृततिरोधत्त बहुरूपविडम्बनः आर्द्रचित्तेन भक्तानां सदानुग्रहवर्षकः आशापाशविमुक्तश्च आशापाशविमोचकः इच्छाधीनजगत्सर्वः इच्छाधीनवपुस्तधा इष्टेप्सितार्थदाता च इच्छामोहनिवर्तकः इच्छोत्तदुःखसञ्चेता इन्द्रियारातिदर्पः इन्दिरारमणाह्लादी नाम साहस्रपूतहृत् इन्दीवरदलज्योति लोचनालङ्कृताननः इन्दुशीतलभाषी च इन्दुवत् प्रियदर्शनः इष्टापूर्तसतैर्लब्धः इष्टदैवस्वरूपधृत् इष्टिकादानसुप्रीतः इष्टिकालयरक्षितः ईशासक्तमनोबुद्धिः ईशाराधनतत्परः ईशिताखिलदेवश्च ईशावास्यार्धसूचकः उच्चारणाधृते भक्ता हृदान्ता उपदेशकः उत्तमोत्तममार्गी च उत्तमोत्तारकर्मकृत् उदासीनवदासीनः उद्धरामीत्युदीरकः उद्धवाय मया प्रोक्तं भागवतमिति ब्रुवन् उन्मत्तस्वाभिगोप्ता च उन्मत्तवेषनामधृत् उपद्रवनिवारी च उपांसुजपबोधकः उमेशामेशयुक्तात्मा ऊर्जितभक्तिलक्षणः ऊर्जितवाक्प्रदाता च ऊर्ध्वरेतास्तथैव च ऊर्ध्वमूलमदः शाखा मस्वथं भस्मसात्करः ऊर्ध्वगतिविधाता च ऊर्ध्वबद्धद्विकेतनः ऋजुहृतम्बरप्रज्ञः ऋणक्लिष्टधनप्रदः ऋणानुबद्धजन्तूनां ऋणमुख्यै फलप्रदः एकाकी चैकभक्तिश्च एकवाक्कायमानसः एकादश्यां स्वभक्तानां स्वतनोकृतनिष्कृतिः एकाक्षरपरज्ञानी एकात्मा सर्वदेशदृक् एकेश्वरप्रतीतिश्च एकरीत्यादृताखिलः ऐक्यानन्दगतद्वन्द्वः ऐक्यानन्दविधायकः ऐक्यकृद्दैक्यभूतात्मा ऐहिकामुष्मिकप्रदः ओंकारादर ओजस्वी औषधीकृतभस्मदः कथाकीर्तनपद्धत्यां नारदानुष्ठितं स्तुवन् कपर्दे क्लेशनाशी च कबीरदासावतारकः कपर्दे पुत्ररक्षार्थ मनुभूत तदामयः कमलाश्लिष्टपादाब्जः कमलायतलोचनः कन्दर्पदर्पविध्वंसी कमनीय गुणालयः कर्ता कर्तान्यथा कर्ता कर्मयुक्तोऽप्यकर्मकृत् कर्मकृत् कर्मनिर्मुक्तः कर्मा कर्मविचक्षणः कर्मबीजक्षयं कर्ता
कर्ता कर्म निर्मूलनक्षमः कर्मव्याधि व्यपोही च कर्मबन्ध विनाशकः कलिमलापहारी च कलौ प्रत्यक्षदैवतं कलियुगावतारश्च कल्युत्थभवभञ्जनः कल्याणानन्तनामा च कल्याणगुणभूषणः कविदास गणुत्राता कष्टनाशकरौषधं काकादीक्षितरक्षायां धुरीणोऽहमितीरकः कानाभिलादपित्राता काननेपानदानकृत् कामजित्कामरूपी च कामसङ्कल्पवर्जितः कामितार्थप्रदाता च कामादिशत्रुनाशनः काम्यकर्मसु सन्न्यस्तः कामेरासक्तिनाशकः कालश्च कालकालश्च कालातीतश्च कालकृत् कालदर्पविनाशी च कालाराजर्तनक्षमः कालशुनकदत्तानं ज्वरं हरेदिति ब्रुवन् कालाग्निसदृशक्रोधः काशीरामसुरक्षकः कीर्तिव्याप्तदिगन्तश्च कुप्नीवीतकलेबरः कुम्भाराग्निशिशुत्राता कुष्ठरोगनिवारकः कूटस्थश्च कृतज्ञश्च कृत्स्नक्षेत्रप्रकाशकः कृत्स्नज्ञश्च कृपापूर्णः कृपया पालितार्भकः कृष्णरामा शिवात्रेया मारुत्यादिस्वरूपधृत् केवलात्मानुभूतिश्च कैवल्यपददायकः कोविदः कोमलाङ्गश्च कोपव्याजः शुभप्रदः कोऽहमिति दिवानक्तं विचारमनुशासकः क्लिष्टरक्षाधुरीणश्च क्रोधजित्क्लेशनाशनः गगनः सौक्ष्म्यविस्तारः गम्भीरमधुरस्वनः गङ्गातीरनिवासी च गङ्गोत्पत्तिपदाम्बुजः गङ्गागिरिरिति ख्याता यतिश्रेष्ठेन संस्तुतः गन्धपुष्पाक्षतैः पूज्यः गतिविद्गतिसूचकः गह्वरेष्ठः पुराणश्च गर्वमात्सर्यवर्जितः गाननृत्यविनोदश्च गालवण्कर्वरप्रदः गिरिसदृशत्यागी गीताचार्यः स एव हि गीताद्भुतार्थवक्ता च गीतारहस्यसम्प्रदः गीताज्ञानमयश्चासौ गीतापूर्णोपदेशकः गुणातीतो गुणात्मा च गुणदोषविवर्जितः गुणागुणेषु वर्तन्ता इत्यनासक्तिसुस्थिरः गुप्तो गुहाहितो गूढो गुप्तसर्वानिबोधकः गुर्वं घृतीव्रभक्तिश्चेत्तदेवालमितीरयन् गुरुर्गुरुर्तमो गुह्यो गुरुपादपरायणः गुर्वी साङ्घ्रि सदा ध्याता गुरुसन्तोषवर्धनः गुरुप्रेमसमालब्धा परिपूर्णस्वरूपवान् गुरूपासनसंसिद्धः गुरुमार्गप्रवर्तकः गुर्वात्मदेवता बुद्ध्या ब्रह्मानन्दमयस्तथा गुरो समाधिपार्श्वस्थ निम्बछायानिवासकृत् गुरुवेङ्कुशसम्प्राप्ता
वस्त्रेष्टिका सदा धृतः गुरुपरम्परादिष्टा सर्वत्यागपरायणः गुरुपरम्परा प्राप्ता सच्चिदानन्दमूर्तिमान् गृहहीनमहाराजो गृहमेधि पराश्रयः गोपीं स्त्राता यथा कृष्ण तथा नाच्ने कुलावनः गोपालगुण्डूरायादि पुत्रपौत्रार्दिवर्धनः गोष्पदीकृतकष्टाब्धिर्गोदावरी तटागतः चतुर्भुजश्चतुर्बाहु निवारी तन्द्रुसङ्कटः चमत्कार्यैः संक्लिष्टौर्भक्तिज्ञानविवर्धनः चन्दनालेपरुष्टानां दुष्टानां दर्शनक्षमः चन्दोर्करादिभक्तानां सदा पालननिष्ठितः चराचरपरिव्याप्ता चर्मदाहेऽप्यविक्रमः चान्भायाख्यपटेलार्धं चमत्कार सहायकृत् चिन्तामग्नपरित्राणे तस्य सर्वभारं वहः चित्रातिचित्रचारित्रा चिन्मयानन्द एव हि चिरवासकृतैर्बन्धैः शिर्डीग्रामं पुनर्गतः चोराद्याहृतवस्तूनि दत्तान्येवेति हर्षितः छिन्नसंशय एवासौ छिन्नसंसारबन्धनः जगत्पिता जगन्माता जगत्त्राता जगद्धितः जगत्स्रष्टा जगत्साक्षी जगद्व्यापी जगद्गुरुः जगत्प्रभुर्जगन्नाथो जगदेक दिवाकरः जगन्मोह चमत्कारः जगन्नाटक सूत्रधृत् जगन्मङ्गलकर्ता च जगन्मायेति बोधकः जडोन्मत्तः पिशाचाभोऽप्यन्तः सच्चित्सुखस्थितः जन्मबन्ध विनिर्मुक्तः जन्मसाफल्यमन्त्रदः जन्म जन्मान्तरज्ञश्च जन्मनाश रहस्यवित् जन्मजल्पमनाद्यत्या जपसिद्धि महाद्युतिः जप्तनाम सुसन्तुष्टा हरिप्रत्यक्षभावितः जपप्रेरितभक्तश्च जप्यनामाजनेश्वरः जलहीनस्थले खिन्ना भक्तार्थं जलसृष्टिकृत् जवारालीति मौलाना सेवने क्लिष्टमानसः जगद्ग्रामात् गुरोर्ग्रामं तस्मात् पूर्वस्थलं व्रजन् जातिर्भेदमतैर्भेद इति भेद तिरस्कृतः जातिविद्याधनैश्चापि हीनानार्द्रहृदावनः जाम्बूनदपरित्यागी जागरूकावितप्रजः जायापत्यगृहक्षेत्र स्वजनस्वार्थवर्जितः जितद्वैत महामोहो जितक्रोधो जितेन्द्रियः जितकन्दर्पदर्पश्च जितात्मा जितषड्रिपुः जीर्णहूणालयस्थाने पूर्वजन्म कृतं स्मरन् जीर्णहूणालयं चाद्य सर्वमर्त्यालयं करः जीर्णवस्त्रसमं मत्वा देहं त्यक्त्वा सुखं स्थितः जीर्णवस्त्रसमं पश्यन् त्यक्त्वा देहं प्रविष्टवान् जीवन्मुक्तश्च जीवानां मुक्तिसद्
सद्गतिदायकः ज्योतिःशास्त्ररहस्यज्ञः ज्योतिर्ज्ञानप्रदस्तथा ज्योक्षः सूर्यं दृशा पश्यन् ज्ञानभास्करमूर्तिमान् ज्ञातसर्वरहस्यश्च ज्ञातब्रह्म परात्परः ज्ञानभक्तिप्रदश्चासौ ज्ञानविज्ञाननिश्चयः ज्ञानशक्तिसमारूढः ज्ञानयोगव्यवस्थितः ज्ञानाग्निदग्धकर्मा च ज्ञाननिर्धूतकल्मषः ज्ञानवैराग्यसन्धाता ज्ञानसञ्छिन्नसंशयः ज्ञानापास्तमहामोहः ज्ञानीत्यात्मैव निश्चयः ज्ञानेश्वरी पठद्दैव प्रतिबन्धनिवारकः ज्ञानं ज्ञेयं ज्ञानगम्यं ज्ञातसर्वपरं मतः ज्योतिषां प्रथमज्योतिर्ज्योतिर्हीनद्युतिप्रदः तपःसन्दीप्ततेजस्वी तप्तकाञ्चनसन्निभः तत्त्वज्ञानार्धदर्शी च तत्त्वमस्यादिलक्षितः तत्त्ववित्तत्त्वमूर्तिश्च तन्द्रालस्य विवर्जितः तत्त्वमालाधरश्चैव तत्त्वसारविशारदः तर्जितान्तकदूतश्च तमसः परः उच्यते तात्या गणपतिप्रेष्ठ तात्यानूल्कर्गतिप्रदः तारकब्रह्मनामा च तमोरजो विवर्जितः तामरसदलाक्षश्च ताराबाह्यासुरक्षकः तिलकपूजिताङ्घ्रिश्च तिर्यग्जन्तुगतिप्रदः तीर्थकृतनिवासश्च तीर्थपाद इतीरितः तीव्रभक्तिनृसिंहादि भक्तालीभूर्यनुग्रहः तीव्रप्रेमविरागाप्ता वेङ्कटेश कृपानिधिः तुल्यप्रिया प्रियश्चैव तुल्यनिन्दात्मसंस्तुतिः तुल्याधिकविहीनश्च तुष्टसज्जनसंवृतः तृप्तात्मा च तृषाहीन स्तृणीकृतजगद्वसुः तैलीकृतजलापूर्णा दीपसञ्ज्वलितालयः त्रिकालज्ञस्त्रिमूर्तिश्च त्रिगुणातीत उच्यते त्रियामायोगनिष्ठात्मा दशदिग्भक्तपालकः त्रिवर्गमोक्षसन्धाता त्रिपुटीरहितस्थितिः त्रिलोकस्वेच्छसञ्चारी त्रैलोक्यतिमिरापहः त्यक्तकर्मफलासङ्ग त्यक्तभोगः सदा सुखी त्यक्तदेहात्मबुद्धिश्च त्यक्तसर्वपरिग्रहः त्यक्त्वा मायामयं सर्वं स्वे महिम्नि सदा स्थितः दण्डधृद्दण्डनार्नाहं दुष्टवृत्तेर्निवर्तकः दम्भदर्पातिदूरश्च दक्षिणामूर्तिरेव च दक्षिणादानकर्तृभ्यो दशधा प्रतिदायकः दक्षिणापार्थनाद्वारा शुभकृत्तत्वबोधकः दयापरो दयासिन्धुर्दत्तात्रेयः स एव हि दरिद्रोऽयं धनी वेति भेदाचारविवर्जितः दहराकाशभानुश्च दग्धहस्तार्भकावनः दारिद्र्यदुःखभीतिघ्नो दामोदर वरप्रदः दानसौण्डस्तथा दान्तर्दानैश्चान्यान् वशं नयन् दानमार्गस्खलत्
तत्पाद नानाचान्दोर्करावनः दिव्यज्ञानप्रदश्चासौ दिव्यमङ्गलविग्रहः दीनदयापरश्चासौ दीर्घदृग्दीनवत्सलः दुष्टानां दमने सक्तः दुरादर्श तपोबलः दुर्भिक्षोऽप्यन्नदाता च दुरादृष्ट विनाशकृत् दुःखशोकभयद्वेष मोहाद्य शुभनाशकः दुष्टनिग्रहशिष्टानुग्रहरूप महाव्रतः दुष्टमूर्खजडादीनामप्रकाश स्वरूपवते दुष्टजन्तुपरित्राता दूरवर्ती समस्तदृक् दृश्यं नश्यं न विश्वास्य मिति बुद्धिप्रबोधकः दृश्यं सर्वं हि चैतन्यमित्यानन्दप्रतिष्ठः देहे विगलितासश्च देहयात्रार्थमन्नभुक् देहो गेहस्ततो मान्तु निन्ये गुरुरितीरकः देहात्मा बुद्धिहीनश्च देहमोह प्रभञ्जनः देहो देवालयस्तस्मिन् देवं पश्येत्युदीरयन् दैवी सम्पत् प्रपूर्णश्च देशोद्धारसहायकृत् द्वन्द्वमोह विनिर्मुक्तः द्वन्द्वातीतविमत्सरः द्वारकामायिवासी च द्वेषद्रोहविवर्जितः द्वैताद्वैतविशिष्टादीन् काले स्थाने विबोधकः धनहीनान् धनाढ्यां च समदृष्ट्यैव रक्षकः धनधेन समत्यागी धरणीधरसन्निभः धर्मज्ञो धर्मसेतुश्च धर्मस्थापनसम्भवः धूमाले उपासनी पत्न्यो निर्वाणे सद्गतिप्रदः धूपखेड़ा पटेल चांद भाई नष्टा स्वस्थानसूचकः धूमयानात् पतत्पाथे वारपत्नी सुरक्षकः ध्यानावस्थितचेताश्च धृत्युत्साहसमन्वितः नतजना वनश्चासौ नरलोकमनोरमः नष्टदृष्टिप्रदाता च नरलोकविडम्बनः नागसर्पे मयूरे च समारूढः षडाननः नानाचान्दोर्कमाहूय तत्सद्गत्यै कृतोद्यमः नानानिम्बोन्करस्यान्ते स्वाङ्घ्रिध्यानलयप्रदः नानादेशाभिधाकारो नानाविधिसमर्चितः नारायणमहाराज संश्लाघितपदाम्बुजः नारायणपरश्चैष तथासौ नामवर्जितः निगृहीतेन्द्रियग्रामः निगमागमगोचरः नित्यसर्वगतस्थाणुर्नित्यतृप्तो निराश्रयः नित्यानदानधर्मिष्ठो नित्यानन्दप्रवाहकः नित्यमङ्गलाधामा च नित्याग्निहोत्रवर्धनः नित्यकर्म नियोक्ता च नित्यसत्त्वस्थितस्तथा निम्बपादपमूलस्थः निरन्तराग्निरक्षिता निस्पृहो निर्विकल्पश्च निरङ्कुशगता गतिः निर्जितकामनादोषः निरासश्च निरञ्जनः
निर्विकल्प समाधिस्थो निरपेक्षश्च निर्गुणः निर्द्वन्द्वो नित्यसत्त्वस्थो निर्विकारश्च निश्चलः निरालम्बो निराकारो निवृत्त गुणदोषकः नूल्कर विजयानन्द महिषां गतिदायकः नरसिंह गणोदास दत्तप्रचारसाधनः नैष्टिक ब्रह्मचर्यश्च नैष्कर्म्य परिनिष्ठितः पंडरी पाण्डुरङ्गाख्यः पाटिलतात्याजिमातुलः पतितपावनश्चासौ पत्रिग्राम समुद्भवः पदविस्पृष्ट गंगाम्भः पदाम्बुजनतावनः परब्रह्मस्वरूपी च परम करुणालयः परतत्व प्रदीपश्च परमार्थ निवेदकः परमानंद निस्यन्दः परं ज्योतिः परात्परः परमेष्टि परन्धाम परमेश्वर ह्येव सः परमः सद्गुरुश्चासौ परमाचार्य उच्यते परधर्म भयात् भक्तान् स्वे स्वे धर्मे नियोजकः परार्धैकान्त सम्भूतिः परमात्मा परागतिः पापतापौघ संहारी पामरव्याज पंडितः पापादासं समाकृष्य पुण्यमार्ग प्रवर्तकः पिपीलिका सुखान्नदः पिशाचे स्वव्यवस्थितः पुत्रकामेष्टियागादेः ऋते सन्तानवर्धनः पुनरुज्जीव तत्प्रेतः पुनरावृत्तिनाशकः पुनः पुनरिहागम्य भक्तेभ्यः सद्गतिप्रदः पुण्डरीकायताक्षश्च पुण्यश्रवणकीर्तनः पुरन्दरादिभक्ताग्र्य परित्राणधुरन्धरः पुराणपुरुषश्चासौ पुरीसः पुरुषोत्तमः पूजा पराङ्मुखः पूर्णः पूर्णवैराग्यशोभितः पूर्णानन्दस्वरूपी च तथा पूर्णकृपानिधिः पूर्णचन्द्रसमाह्लादी पूर्णकामश्च पूर्वजः प्रणतपालनोद्युक्तः प्रणतार्ति हरस्तथा प्रत्यक्षदेवतामूर्तिः प्रत्यगात्मा निदर्शकः प्रपन्नपारिजातश्च प्रपन्नानां परागतिः प्रमाणातीतचिन्मूर्तिः प्रमादाभिधमृत्युजित् प्रसन्नवदनश्चासौ प्रसादाभिमुखद्युतिः प्रशस्तवाक् प्रशान्तात्मा प्रियसत्यमुदाहरन् प्रेमदः प्रेमवश्यश्च प्रेममार्गैकसाधनः बहुरूपाणि गूढात्मा बलदृप्तदमक्षमः बलातिदर्पभय्याजी महागर्व विभञ्जनः बुद्धसन्तोषदश्चैव बुद्धः बुद्धजनावनः बृहद्बन्ध विमोक्ता च बृहद्भारवः क्षमः ब्रह्मकुलसमुद्भूतः ब्रह्मचारी व्रतस्थितः ब्रह्मानन्दामृते मग्नः ब्रह्मानन्दः स एव च ब्रह्मानन्दलसदृष्टिः ब्रह्मवादी बृहत्
श्रवः ब्राह्मणस्त्रीविसृष्टोल्का तर्जितस्वाकृतिस्थता ब्रह्मणानामसीदिस्तः ब्रह्मण्यो ब्रह्मवित्तमः भक्तदास गणो प्राणा मानवृत्त्यादिरक्षकः भक्तात्यन्तहितैषी च भक्ताश्रितदयापरः भक्तार्धे धृतदेहश्च भक्तार्धे दग्धहस्तकः भक्तपरागतिश्चासौ भक्तवत्सल एव च भक्तमानसवासी च भक्तातिसुलभस्तथा भक्तभवाब्धिपूतश्च भगवान् भजतां सुहृत् भक्तसर्वस्वहारी च भक्तानुग्रहतारकः भक्तरास्न्यादिसर्वेषाम् अमोघाभयसम्प्रदः भक्तावनसमर्दश्च भक्तावनधुरन्धरः भक्तभावपराधीनः भक्त्यात्यन्तहितौषधम् भक्तावनप्रतिज्ञश्च भजतामिष्टकामधुक् भक्तहृत्पद्मवासी च भक्तिमार्गप्रदर्शकः भक्ताशयविहारी च भक्तसर्वमलापहः भक्तबोधैकनिष्ठश्च भक्तानां सद्गतिप्रदः भद्रमार्गप्रदर्शी च भद्रं भद्रमिति ब्रुवन् भद्रस्रवश्च भन्नूमायि साध्वी महितशासनः भयसन्त्रस्तकापर्दे मोघा भयवरप्रदः भयहीनो भयत्राता भयकृद्भयनाशनः भववारिधिपूतश्च भवलुण्ठनकोविदः भस्मदाननिरस्ताधि व्याधिदुःखाशुभाखिलः भस्मसात्कृतभक्तारी भस्मसात्कृतमन्मदः भस्मपूतमसीदिस्तः भस्मदग्धाखिलामयः भागोजी कुष्ठरोगग्नः भाषाखिलसुवेदितः भाष्यकृद्भावगम्यश्च भारसर्वपरिग्रहः भागवत सहायश्च भावनाशून्यतः सुखी भागवत प्रदानश्च तथा भागवतोत्तमः भाटे द्वेषं समाकृष्य भक्तिं तस्मै प्रदत्तवान् भिल्लरूपेण दत्ताम्बः भिक्षा न दानशेषभुक् भिक्षाधर्ममहाराजो भिक्षौघदत्तभोजनः भीमाजीक्षय पापघ्न तथा भीम बलान्वितः भीतानां भीतिनाशी च तथा भीषणः भीषाचालितसूर्याग्नि मघवन्मृत्युमारुतः भुक्तिमुक्तिप्रदाता च भुजगाद्रक्षितप्रजः भुजङ्गरूपमाविश्य सहस्रजनपूजितः भुक्त्वा भोजनदातॄणां दग्धप्रागुत्तराशुभः भूटिद्वारा गृहं बद्ध्वा कृतसर्वमतालयः भूभृत्समोपकारी च भूमासौ भूषयास्तथा भूतशरण्यभूतश्च भूतात्मा भूतभावनः भूतप्रेतपिशाचादीन् धर्ममार्गे नियोजयन् भृत्यस्य
भृत्यसेवाकृत् भृत्यभारवहस्तथा भेकं दत्तवरं स्मृत्वा सर्वस्यादपि रक्षकः भोगैश्वर्यश्वसक्तात्मा भैषज्येभिषजाम्बरः मार्गरूपेण भक्तस्य रक्षणे तेन ताडितः मन्त्रघोषमसीदिस्तः मदाभिमानवर्जितः मधुपानभ्रुसासक्तिं दिव्यशक्त्या व्यपोहकः मसीध्यां तुलसीपूजाम् अग्निहोत्रं च शासकः महावाक्यः सुधामग्नः महाभागवतस्तथा महानुभावतेजस्वी महायोगेश्वरश्च सः महाभयपरित्राता महात्मा च महाबलः माधवराय देशपाण्डे सख्युः साहाय्यकृत्तधा मानापमानयोस्तुल्यः मार्गबन्धुश्च मारुतिः मायामानुषरूपेण गूढैश्वर्यपरात्परः मार्गस्थदेव सत्कारः कार्य इत्यनुशासिता मारीग्रस्थभूटित्राता मार्जालोच्छिष्टभोजनः मिरीकरं सर्पगण्डात् दैवाज्ञाप्ताद्विमोचयन् मितिवाक्मिति भुक्चैव मित्रे शत्रौ सदा समः मीनातायि प्रसूत्यर्थं प्रेषिताय रथं ददत् मुक्तसङ्ग आनं वादी मुक्तसंसृतिबन्धनः मुहुर्देवावतारादि नामोच्चारणनिवृत्तः मूर्तिपूजानुशास्ता च मूर्तिमानप्यमूर्तिमान् मूले शास्त्री गुरोर्घोलप महाराजस्य रूपधृत् मृतसूनुं समाकृष्य पूर्वमातर्योजयन् मृदालयनिवासी च मृत्युभीतिव्यपोहकः मेघश्यामाय पूजार्थं शिवलिङ्गमुपाहरन् मोहकलिलतीर्णश्च मोहसंशयनाशकः मोहिनीराजपूजायां कुलकर्ण्यपानियोजकः मोक्षमार्गसहायश्च मौनव्याख्याप्रबोधकः यज्ञदान तपोनिष्ठः यज्ञशिष्टान्नभोजनः यतीन्द्रियमनोबुद्धिः यतिधर्मसुपालकः यतो वाचो निवर्तन्ते तदानन्दः सुनिष्ठितः यत्नातिशयसेवाप्ता गुरुपूर्णकृपाबलः यथेच्छा सूक्ष्मसञ्चारी यथेष्टदानधर्मकृत् यन्त्रारूढं जगत्सर्वं मायया भ्रामयत् प्रभुः यमकिङ्करसन्त्रस्ता सामन्तस्य सहायकृत् यमदूत परिक्लिष्टा पुरन्दर सुरक्षकः यमभीति विनाशी च यवनालयभूषणः यशसापि महाराजः यशः पूरितभारतः यक्षरक्षः पिशाचानां सान्निध्यादेव नाशकः युक्तभोजननिद्रश्च युगान्तरचरित्रवित् योगशक्तिजितस्वप्नः योगमाया समावृतः योगवीक्षणसन्दत्ता परमानन्दमूर्तिमान् योगिभिर्ध्यानगम्यश्च योगक्षेमवहस्तथा रथस्य रजताश्वेषु
हृतेष्वम्लानमानसः रसश्च रससारज्ञः रसनारसजिच्छसः रसोऽप्यस्य परं दृष्ट्वा निवर्ति तमहायसः रक्षणात् पोषणात् सर्वा पितृमातृगुरुप्रभुः रागद्वेषवियुक्तात्मा राकाचन्द्रसमाननः राजीवलोचनश्चैषः राजभिश्चाभिवन्दितः रामभक्तिप्रपूर्णश्च रामरूपप्रदर्शकः रामसारूप्यलब्धश्च रामसायीति विश्रुतः रामदूतमयश्चासौ राममन्त्रोपदेशकः राममूर्त्यादिसंकर्ता रासने कुलवर्धनः रुद्रतुल्य प्रकोपश्च रुद्रकोपदमक्षमः रुद्रविष्णुकृताभेदः रूपिणी रूप्यमोहजित् रूपे रूपे चिदात्मानं पश्यध्वमिति बोधकः रूपाद्रूपान्तरं यातो मृत इत्यभयप्रदः रेगेसि सोऽर्थधाम्दस्य सतां गतिविधायकः रोगदारिद्र्यदुःखादीन् भस्मदानेन वारयन् रोदनातार्द्रचित्तश्च रोमहर्षादवाकृतिः लघ्वासी लघुनिद्रश्च लब्धा स्वग्रामणिस्तुतः लगुडोद्धृतरोहिल्ला स्तम्भनादर्पणासकः ललिताद्भुतचारित्रः लक्ष्मीनारायणस्तथा लीलामानुषदेहस्थो लीलामानुषकर्मकृत् लेले शास्त्री श्रुतिप्रीत्या मसीदी वेदघोषणः लोकाभिरामो लोकेशो लोलुपत्वविवर्जितः लोकेषु विहरंश्चापि सच्चिदानन्दसंस्थितः लोनिवार्ण्य गणोदासं महापायाद्विमोचकः वस्त्रवद्व पुरुद्वीक्ष्य स्वेच्छत्यक्तकलेबरः वस्त्रवद्देहमुत्सृज्य पुनर्देहं प्रविष्टवान् वन्ध्यादोषविमुक्त्यद्धं तद्वस्त्रे नारिकेलदः वासुदेवैकसन्तुष्टिः वादद्वेषमदाप्रियः विद्याविनयसम्पन्नो विधेयात्मा च वीर्यवान् विविक्तदेशसेवी च विश्वभावनभावितः विश्वमङ्गलमाङ्गल्यो विषयात् संहृतेन्द्रियः वीतरागभयक्रोधः वृद्धान्धेक्षणसम्प्रदः वेदान्ताम्बुजसूर्यश्च वेदिस्थाग्निविवर्धनः वैराग्यपूर्णचारित्रः वैकुण्ठप्रियकर्मकृत् वैहाय सगतिश्चासौ व्यामोहप्रशमौषधं शत्रुच्छेदैकमन्त्रं सा शरणागतवत्सलः शरणागतभीमाजी स्वान्धभेकादिरक्षकः शरीरस्था शरीरस्थः शरीरानेकसम्भृतः शश्वत्परार्धसर्वेहः शरीरकर्म केवलः शाश्वतधर्मगोप्ता च शान्तिदान्ति विभूषितः शिरस्तम्भितगङ्गाम्भः शान्ताकारः स एव च शिष्टधर्ममनुप्राप्य मौलानापादसेवितः शिवदः शिवरूपश्च शिवशक्ति
कीर्तियुतस्तथा सिरियानसुतोद्वाहं यथोक्तं परिपूरयन् शीतोष्ण सुखदुःखेषु समः शीतलवाक्सुदः शिर्डिन्यस्तगुरोर्देहः शिर्डित्यक्तकलेबरः शुक्लाम्बरधरश्चैव शुद्धसत्त्वगुणस्थितः शुद्धज्ञानस्वरूपश्च शुभाशुभविवर्जितः शुभ्रमार्गेण नेतानॄन् तद्विष्णोः परमं पदं सेलुगुरुकुले वासी शेषसायी तथैव च श्रीकण्ठः श्रीकरः श्रीमान् श्रेष्ठः श्रेयो विधायकः श्रुतिस्मृतिस्थिरोरत्ना विभूषितपदाम्बुजः श्रेयान् स्वधर्म इत्युक्त्वा स्वे स्वे धर्मनियोजकः सखारामसशिष्यश्च सकलाश्रयकामदुक् सगुणो निर्गुणश्चैव सच्चिदानन्दमूर्तिमान् सज्जनमानसव्योमा राजमान सुधाकरः सत्कर्मनिरतश्चासौ सत्सन्तानवरप्रदः सत्यव्रतश्च सत्यं च सत्सुलभोऽन्यदुर्लभः सत्यवाक् सत्यसङ्कल्पः सत्यधर्मपरायणः सत्यपराक्रमश्चासौ सत्यद्रष्टा सनातनः सत्यनारायणश्चासौ सत्यतत्त्वप्रबोधकः सत्पुरुषः सदाचारः सदा परहिते रतः सदा क्षिप्त निजानन्दः सदानन्दश्च सद्गुरुः सदा जनहितोद्युक्तः सदात्मा च सदाशिवः सदार्द्रचित्तः सद्रूपी सदाश्रयः सदाजितः संन्यासयोगयुक्तात्मा सन्मार्गस्थापनव्रतः सबीजं फलमादाय निर्बीजं परिणामकः समदुःखसुखस्वस्थः समलोष्टास्मकाञ्चनः समर्थसद्गुरुश्रेष्ठः समानरहितश्च सः समाश्रितजनत्राणा व्रतपालनतत्परः समुद्रसमागाम्भीर्यः सङ्कल्परहितश्च सः संसारतापहार्यं घ्रीः तथा संसारवर्जितः संसारोत्तारनामा च सरोजदलकोमलः सर्पादिभयहारी च सर्परूपेऽप्यवस्थितः सर्वकर्मफलत्यागी सर्वत्र समवस्थितः सर्वतः पाणिपादश्च सर्वतोक्षि शिरोमुखः सर्वतः श्रुतिमन्मूर्तिः सर्वमावृत्य संस्थितः सर्वधर्म समत्राता सर्वधर्म सुपूजितः सर्वधर्मान् परित्यज्य गुर्वी संसरणं गतः सर्वधी साक्षिभूतश्च सर्वनामाभिसूचितः सर्वभूतान्तरात्मा च सर्वभूताशयस्थितः सर्वभूतादिवासश्च सर्वभूतहिते रतः सर्वभूतात्मभूतात्मा सर्वभूतसुहृच्छसः सर्वभूतनिसोनिद्रः सर्वभूतसमादृतः सर्वज्ञः सर्ववित् सर्वः सर्वमतसुसम्मतः सर्वब्रह्ममयं द्रष्टा सर्वशक्त्युपबृंहितः
सर्वसङ्कल्पसन्न्यासी तथा सङ्गविवर्जितः सर्वलोकशरण्यश्च सर्वलोकमहेश्वरः सर्वेशः सर्वरूपी च सर्वशत्रुनिबर्हणः सर्वैश्वर्यैकमन्त्रं च सर्वेप्सितफलप्रदः सर्वोपकारकारी च सर्वोपास्यपदाम्बुजः सहस्रशीर्षमूर्तिश्च सहस्राक्षः सहस्रपात् सहस्रनामसुश्लाघी सहस्रनामलक्षितः साकारोऽपि निराकारः साकाराच्च सुमानितः सायीति सज्जनैः प्रोक्तः सायी देवः स एव हि साई राम साईनाथश्च साई सः साई सत्तमः सालोक्य सार्ष्टि सामीप्य सायुज्यपददायकः साक्षात्कृतः हरिप्रीत्या सर्वशक्तियुतश्च सः साक्षात्कारप्रदाता च साक्षान्मन्मथमर्दनः सिद्धेशः सिद्धसङ्कल्पः सिद्धिदः सिद्धिवाङ्मुखः सुकृतदुष्कृतातीतः सुखेघ विगतस्पृहः सुखदुःखसमश्चैव सुधास्यन्दिमुखोज्ज्वलः स्वेच्छामात्रजडद्देहः स्वेच्छोपात्ततनुस्तदा स्वीकृतभक्तरोगश्च स्वे महिम्नि प्रतिष्ठितः हरे साठे तथानानां कामदेः परिरक्षकः हर्षमर्ष भयोद्वेगैर्निर्मुक्त विमलाशयः हिन्दुमुस्लिं समूहानां मैत्रीकरणतत्परः हूङ्कारेणैव सुक्षिप्रं स्तब्धप्रचण्डमारुतः हृदयग्रन्थिभेदी च हृदयग्रन्थिवर्जितः क्षान्तानन्तदौर्जन्यः क्षितिपालादिसेवितः क्षिप्रप्रसाददाता च क्षेत्रीकृतस्वशिर्डिकः इति श्री शिर्डी साई सहस्रनामस्तोत्रम् सम्पूर्णम्।